ॐ श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता अथ सप्तमोऽध्यायः ज्ञानविज्ञानयोगः श्रीभगवानुवाच मय्या सक्तमनाः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रम् मां यथा ज्ञास्यसि तत् शृणो ज्ञाननम् देहम् सविज्ञानम् इदम् वक्ष्याम्यशेषतः ज्ञातव्यमवशिष्यते मनुष्याणाम् सहस्रेषु यतति सिद्धये यततामपि सिद्धानाम् कश्चिन्माम् वेत्ति तत्त्वतः अनलो वायुः खम् मनो बुद्धिरेव च अहङ्कारः इति ये भिन्ना प्रकृतिरष्टध अपरेयमितस्त्वन्याम् प्रकृतिम् विद्धि मे पराम् जीवभूताम् महाबाहो ययेदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदम् प्रोतम् सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययो प्रणवः सर्ववेदेषु शब्दः के पौरुषम् नृषु पुण्यो गन्धः पृथिव्याम् च तेजश्चास्मि विभावसौ जीवनम् सर्वभूतेषु तपश्चास्मि तपस्विषु बीजम् माम् सर्वभूतानाम् विद्धिपार्थसनातनम् बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलम् बलवताम् चाहम् कामरागविवर्जितम् धर्मा विरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावाः राजसा तामसाश्च ये मत्तः एवेति तान् विद्धि न त्वहम् तेषु ते मयि त्रिभिर्गुणमयैर्भावैः येभिः सर्वमिदम् जगत् मोहितम् नाभिजानाति मामेभ्यः परमव्ययम् दैवीह्येषा गुणमयी मम मायादिरत्यया मामे वये प्रपद्यन्ते मायामेताम् तरन्ति ते न माम् दुष्कृतिनो मूढाः प्रपद्यन्ते न राधमाः माययापहृतज्ञानाः आसुरम् भावमाश्रिताः चतुर्विधा भजन्ते माम् जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषाम् ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहम् स च मम प्रियः उदार सर्व एवैते ज्ञानीत्वात्मैव मे मतम् आस्तितः स हि युक्तात्मा मामेवानुत्तमां गतिम् बहूनाम् जन्मनामन्ते ज्ञानवान् माम् प्रपद्यते वासुदेवः सर्वमिति स महात्मासु दुर्लभः कामैस्तैस्तैर्हृतज्ञाना प्रपद्यन्तेऽन्यदेवताः तम् तम् नियममास्ताय प्रकृत्या नियतास्वया यो यो याम् याम् तनुम् भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलाम् श्रद्धाम् तामेव विदधाम्यहम् सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवत्तु फलम् तेषाम् तद्भवत्यल्पमेधसाम् देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तम् व्यक्तिमापन्नम् मन्यन्ते माम बुद्धयः परम् भावम् अजानन्तः मामव्ययमनुत्तमम् नाहम् प्रकाशः सर्वस्य योगमायासमावृतः मूढोऽयम् नाभिजानाति लोको मामजमव्ययम् वेदाहम् समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि माम् तु वेद न कश्चन इच्छा द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहम् सर्गे यान्ति परन्तपम् येषाम् त्वन्तगतम् पापम् जनानाम् पुण्यकर्मणाम् ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते माम् दृढव्रता जरामरणमोक्षाय माश्रित्य यतन्ति ये ते ब्रह्म कृत्स्नम् अध्यात्मम् कर्म चाखिलम् साधिभूताधिदैवम् माम् साधियज्ञम् च ये विदुः प्रयाणकालेऽपि च माम् ते विदुर्युक्तचेतसः ॐ तत्सद् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः